गणपतये नमः। ॐ जवाकुसुमशङ्काशं कश्यपेयं महद्युतिं दन्तारिं सर्वपापघ्नं प्रणतस्मि दिवाकरम्। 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 ॐ
जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं
सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं काश्यपेयं महाद्युतिं दान्तारिं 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 सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जवाकुसुमशङ्काशं काश्यपेयं महाद्युतिं दान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जवाकुसुमशङ्काशं काश्यपेयं महाद्युतिं दान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जवाकुसुमशङ्काशं काश्यपेयं महाद्युतिं दान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जवाकुसुमशङ्काशं काश्यपेयं महाद्युतिं दान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
जवाकुसुमशङ्काशं कश्यपेयं महद्युतिं दन्तारिं सर्वपापघ्नं प्रणतस्मि दिवाकरम् ॐ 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 जवाकुसुमशङ्काशं कश्यपेयं महद्युतिं दन्तारिं सर्वपापघ्नं प्रणतस्मि दिवाकरम् जवाकुसुमशङ्काशं कश्यपेयं महद्युतिं दन्तारिं सर्वपापघ्नं प्रणतस्मि दिवाकरम् ॐ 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 जवाकुसुमशङ्काशं कश्यपेयं महद्युतिं दन्तारिं सर्वपापघ्नं प्रणतस्मि दिवाकरम् जवाकुसुमशङ्काशं कश्यपेयं महद्युतिं दन्तारिं सर्वपापघ्नं प्रणतस्मि दिवाकरम् ॐ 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 जवाकुसुमशङ्काशं कश्यपेयं महद्युतिं दन्तारिं सर्वपापघ्नं प्रणतस्मि दिवाकरम् ॐ
जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जवाकुसुमशङ्काशं कश्यपेयं महाद्युतिं दन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 सूर्याय नमः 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 ॐ सूर्याय नमः